Maruke Kadisa Toyi Kalu Parang Chopi Sukinaga Babasnegi Sogam Supago Paridapye Chakimidam Ahitiste Mabhute Varadakadaparam Prasamayane Bhagavato Sam Jatiti Guruma Hamsadamana Kemukte Bhuyo Bhimi Kavagi Karuna Yavaduriyate Agam Davat Deva Pragikarivitata Pralapitaka Puranite Bhade Varadadavaneshamini Vasani Eda Sakti Vyakam Natuliditi Sheva Virajayan Sri Hare Namaga Sarvatra Govindanama Sankirtanam Govinda Govinda. Please, எல்லாரும் ஒரு ஸ்லோகம் இந்த பக்கம் ஒரு ஸ்லோகம் அந்த பக்கம் மாற்றி மாற்றி எப்போ நம்ம சொல்லுவோம் இல்லையா எல்லா சம்பவத்தையும் அதே மாதிரி மாற்றி மாற்றி சொல்லுங்க நல்லா இருக்கும். இந்த பக்கம் இவர் ரெண்டாவது முதல்ல எடுப்பார். ஏவம் துர்லப்ய வஸ்துன்யபி சுலபதயா ஹஸ்தலப்தே கல்யதா மம குரஷதாவதீம் கல்யதே பவதுபாசனம் யயா ஸ்பஷ்டமஷ்டவித யோகச்சர்யயா पुष्टया सुतव तुष्टिमाप्नुया ब्रह्मचर्य दृढतादिभिर्यमैहि आप्रवादिनियमै च पाविताः पूर्णगे दृढमणि सुवासनं पङ्कजाद्यमपि वा भवत्पराग पारमन्दरनुचिन्त्य सन्दतं प्राणवायुमभियम्य निर्मलाग इन्द्रियाणि विषयादतापकृत्य भवदुपासनोन्मुखाः अस्फुटेवमपि संप्रयत्नतो धारयेम दिशना मुहुर्मुहुः तेन भक्तिरसमन्तरागताम् उद्भगेम भवदङ्घ्रिचिन्तकाः स्फुटावयवभेदसुन्दरम् त्वद्वपुःसुचिरशीलनावसात् आश्रमं मनसि चिन्तयामहे ज्ञानयोगनिरतस्तदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताघृतात्मना सान्द्रमोदरसरूपमान्दरं ब्रह्मरूपमयि देव भासते तत्समासदनरूपिणी सिद्धिं तत्समाधिमयि विश्वनायक आश्रित पुनरद परिच्युतो आरभे मगिच धारणाधिकम् इत्थमभ्यसन निर्भरो लसति तत्परात्मसुख कल्पितोत्सवाः मुक्त भक्तकुल मौलिकाङ्गकाः सञ्चरेम सुगनारदाधिपते समाधि विजये तु यः पुनः मंशुमोक्षरसिकक्रमेण वा योगवस्य मह्यं षडाश्रयैः उन्नयत्य यशुषं नयासनैः निर्गते कमपि सन्ध्यजन्नतो लीयते त्वयि परे निराग्रगः लोकलोककुलीदुमोदगः साधमेव करणैर्निरीयते अग्निवासरवलर्षवर्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदव कृपपदान्तमीयते स्थितोदमगरालये यदा शेषवर्तदगनोष्मनाद्यते लीयते भवदुपाश्रयस्तदा वेदसत्पदमतः पुरैव वा तत्र वादभवते दवावसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविविद्य जगकण्डमोजसा तस्य सच्चिद्यो तत्तदात्मकतया विशंसुकी याविदे पदमनावृतं विभो अर्चिराधिगतिमीदृशिं व्रजन् विच्छुतिं न भजते जगत्पदे सच्चिदात्मक भवद्गुणोदया उच्चरन्दमनिलेशभागिम श्रीहरये नमः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द व्यक्ताव्यक्तमिदं न किञ्चिदभवेत् प्राकृतप्रक्षये मायायां गुणसाम्यलोक्यविकृतौ त्वय्यागतां लयं नो
साक्षीधिगीतो भवान् भेदैस्तं प्रतिबिम्बितोऽपि विशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात् भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धिदत्तमसद्रव्योऽसौ महानुच्यते सोगं त्रिगुणक्रमात्रिविदता आसाध्य वैकारिको भूयस्तैजसतामसो विधिभवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतनिशावादार्कपास्यश्विनो वाग्मित्राच्युतमित्रकान् विदुविदे श्रीरुद्रशारीरकान् मदो महोदजरसं तोयं च गन्धं मगे एवं माधव पूर्वपूर्वगणना आद्याध्यधर्मानिदं बोधग्राममिमं त्वमेव भगवन् प्रहासयस्तामसा पूर्वशिष्टसलिले निर्भातोऽसि मरुत्पुरा दिवसमा प्रायस्व सर्वमया श्रीहरये नमः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द एवं चतुर्दश जगन्मयदाङ्कदस्य पादालमीश तव पादतलं वदन्ते पावोर्धवेशमपि देवरसादलं ते गुल्फद्वयं खलु महाधलमद्भुतात्मन् गङ्गेतलादलमतो सुदलं जगानो किञ्चोरुभागयुगलं विदलातरे द्वे चोणीदलं जगनमन्तरमङ्गनाभे चक्रनिलय तव चक्रबाणे ग्रीवामगस्तव मुखं जगनस्तवस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरपि अन्येर्विदत्तवपुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वदन्त छन्दांसि केशवगदा सर्वकेशवासा उल्लासिशिल्ययुगलं त्रिविनस्य केहो भस्मानि रात्रिदिवसो सुधाकरनेत्रे निःशेष विश्वरचनाच्च कटाक्षमोक्षग कर्णोद्दिशोऽसि युगलं नवनासिके ते लोभप्रवेश भगवन्नतरोत्तरोष्टौ ताराग्रना च दशना समनच्च दंसा मायाविलासहसितौ सुसितं समीरो जिह्वा जलौ वसनमीशसुन्तपन्ति सिद्धादयस्वरगणा मुखरन्ध्रमग्ने देवाभुजासनयुगं नवधर्मदेवः पृष्ठं तदन्मयिनदेव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष पुष्ये समुद्रनिवहा वसनं दुसन्ध्ये सेव
प्रजापतिरसो वृषणो च मित्रः स्थलमृगगणा पतयो नकास्ते अच्युतशयनमुखमनं तु कालः विभ्राजवर्णभवनं वदनाब्जबाहो चारुयुक्तचरणं करुणाम्बुदेते संसारचक्रमयि चक्रधरक्रियासे वीर्यं बकासुरगणोऽस्ति कुलानि शैलाः नाट्यसरिसमुदयस्तरवरोमदीयादिदं बभुरनिर्वचनीयमीश ईदृग्जगन्मयवभोस्तव कर्मभाजा कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मबहुषे विमलात्मने ते वादालयादिनमोऽस्तु निरुन्दिरोगाः श्रीहरये नमः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योक्तं खलु सत्यलोकनिलये जातोऽसि दादा स्वयं यं संसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं योगोऽस्मीतरजो विकारविकस नानासुसंसारसखः स्वयं विश्वविसर्गदग्धहृदयः संवर्षमानस्वयं बोधं कल्वनवाप्य विश्वविषयं सिद्धाकुलस्तस्ति वा तावत्त्वं जगदां पदे तव दधे एवं वैहायसे वाणी मे नमसि सरस्वती सोममवदत्पुमामिति जलापूर्णे जगन्मण्डले दिष्ट्वेष किमप्यनीशितवदा वाक्यकमुत्पश्यता दिव्यं वर्षसहस्रमात्कतपसा तेन त्वमाराधितः तस्मै दर्शितवानसि सुनिलयं वैकुण्ठमेघाद्भुतम् आया यत्र कदा विनो विकुरुते आये जगद्यो बहिः सोगक्रोधविमोदसत्त्वसंवादभावासुदूरं गधाः सान्द्रानन्दधरी च यत्र परमः ज्योतिप्रकाशात्मके तत्ते रामविभाविधं विजयते वैकुण्ठरूपं विभो सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द यस्मिन्नाम चतुर्भुजः हरिमणिश्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजत्विमानालयाः भक्तिप्राप्ततथाविदोन्नतपदा दिव्यन्ति जनाः तत्ते दामनिरस्त सर्वसमलं वैकुण्ठरूपं जये नानादिव्यवदोदनैरभिवृता विद्युल्लधातुल्यया विश्वमादनृत्यकातदया विद्योदिता शान्तरा तत्पादाम्बुज सौरभैककुतुकादि लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रक्षणाभ्यासितं भास्करकोटिलसकिरीटकटकाख्याकल्पति प्राकृते श्रीवत्स विश्वेशं तव रूपमैश्वरविदे तत्ते विभो भातु मे सत्रेण चक्रं दिशा आवृण्वानमुदारमन्दासित चन्द्रप्रसन्नाननो राजकम्बगदारी कन्दर श्रीमद्भुजो मण्डलो सृष्टिकरं वपुस्तव विभो मद्रोगमुद्वासयेति संभ्रम कमलपूतपादपादोरुहे हर्षावेशवशम्बतो निपतिता प्रीत्याकृतार्थीर्भवन्नि ज्ञानस्यैव मनीषितं मम विभो ज्ञानं तदा पादय द्वैतभवस्वरो भवनविद्या षष्ठकं दाम्भजे आदाम्रे चरणे विनम्रमततं स्पृशन्नि बोधस्ते भविदान सर्गविधिः बन्धोऽपि सञ्जायते भाषगिरं प्रदोषनिधरां तच्चित्तगूढस्वयं
സർവത്ര ഗോവിന്ദ നാമ സങ്കീർത്തനം ഗോവിന്ദ ഗോവിന്ദ ഏവം തവ പ്രാകൃത പ്രക്ഷയാന്തി. ஒரே ஒரு நிமிஷம் சரியா சேர்த்து வரல சொல்றேன். அந்த பக்கம் ஒண்ணு இந்த பக்கம் ஒண்ணு சொல்லுங்க. கரெக்டா இருக்கும் அப்பதான். சரியா சேர்ந்து வரல. एवं तव प्राकृत प्रशयान्ते प्रामे कल्पे ख्यातिमेलत्त जन्म ब्रह्मा भूयस्त्वत्त एवाप्यभेदानि सृष्टिं चक्रे पूर्वकल्पोपमानं सोऽयं चतुर्युगसहस्रमिदान्यहानि दावन्निदाचरजनि बहुशो निनाय निद्राजसौ त्वयिलीय समं ससृष्टैः नैमित्तिकप्रेमं प्रदोष्य रात्रिम् अस्मादृशां पुनरकर्मकृत्य तुल्यं सृष्टिं करोत्यनुदिनं समव प्रसादात् ब्राह्मकल्पजनुषां सपरायुषान्तो सप्त प्रबोधन समास्ति तथापि सृष्टिः पञ्चाशदत्तमधुना स्वयोत्तरूपं एकं परातमधुः यदि वर्तते सौ तत्रार्धरात्रिजनिता कथयामि भूमन्ये पश्चाद्दिना वदने सबवत्तिलासानि दिनावसानि दशरोजयोनिः सुषुप्तिकामस्तैसन्निलीये जगन्ति चद्वज्जडरं समीयुगो तदेदमेव नवमास विश्वं तदैव वेशे पर्यायिशेषे जलैकशेषे भुवनेश्वशेषे आनन्दसान्द्र भवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादि सदा किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवदाम्ना चतुर्युगान् सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वदीये कालाख्यशक्तिं प्रथमा प्रबोधा प्रबोधयत्वं किल विश्वनाथ जलगर्भसायिने विलोक्य लोकान् अखिलान् प्रलीलान् तेष्वेव सूक्ष्मात्मतया निजान्तकेषु विश्वेषु तदा तदृष्टे तदस्वदीया तैलाभिरन्ध्राति उदञ्चितं किञ्चन दिव्यपद्मं नीलनिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्बोरुगकुड्मलं ते करे भरतो यपदे प्ररूढा बहिर्निरीदं परितस्फुरद्भिः सदामभिर्ध्वान्तमलं न्यगृह्ण समुल्लवक्त्रे निरणामि चित्रे तस्मिन् भवति त्रिदेशरोजे सपत्नजन्म विधिराविलासे स्वयं प्रभुता किल वेदराशिः अस्मिन् परात्मन् अनुपात्मकल्पे त्वमित्तमुत्ता विलवत्मयोनिः अनन्तभूमा ममरोदरासे सर्वत्र गुरुवे नमः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द सिद्धस्थ कमलोद्भव तव किनाभिभङ्गे रुगे कुदस्थितमम्बुदौ उदितमित्यनालोकये तदीक्षण कुतूहला प्रतिदिशं बिभर्ताननः सदुर्वदनतामः विकसदष्टदृष्ट्यम्बुजा महानवविगोनिरं कमलमेव दत्ते वदौ विलोक्य आशयो तपदनं किमपि कारणं सम्भवे इति स्म कृतनिश्चय सकलनालरन्ध्राध्वना स्वयोगबलविद्यया समपरुद्धतां प्रौढति त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् तदा सकलनालिका विवरमार्गो मार्गयन्ने प्रयसकलवत्सरां किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुमनिषन्न एकाग्रते समाधिबलमादरे सदेन परिवसरे दृढसमाधिबन्धोलस प्रबोधविशदीकृत सकलपद्मिनी सम्भवः अदृष्टकरमद्भुतं तव गिरूपमन्ददश रसदष्टपरितुष्टके भुजगभोगभागाश्रयम्
వైభవ శ్రీపదే హరే జయ జయ ప్రభో పదముపైషి దృష్టాదృశో పురుషదియమాసు మే భువన నిర్మితో కర్మణ హేదే దృగణవర్ణిత సుగుణ భంగిమా భాగిమా స్వభువనత్రయే రసనదక్షదామక్షదా గృహానమధునగ్రహో గురుతవచ్చ భూయో విదే భవత్వయ సాధనే మహైష్య భక్తిరత్యుత్తరే సతం కృతతపస్తత సకల దివ్య సంవత్సరా అవాప్య సర్వో బలం మదిబలం చ పూర్వాధికం ఉదిశ్యమంచితం వయసి పంకజం వాయునా భవద్బల విజృంభిత వనపాతసి పీతవాన్ తవైవ కృపయా పునః సరసి తేన జేనైవ తః ప్రకల్పభువనత్రయే సదా విదకృపాపరో గురుర్మరో పురాణీశ్వర త్వమాసు పరిపాటి మాం గురుదయోక్షితైరీక్షితైః శ్రీహరయే నమః సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద గోవింద వైకుంఠవర్ధిత బలోత భవత్ప్రసాదాత్ అంబోజయో నిరసజత్కిల జీవదేహాన్ సాసూని భూరుగమయాని తథా తిరశ్చాం జాతి మనుష్య నిభవానపి దేవవేద మిథ్యాగ్రహాస్మతి రాగవికోపభీతిః అజ్ఞానవృత్తిమితి పంచవిదాం సృష్ట్వా ఉద్దామతామసపదార్థ విధానదూనగ తేనే త్వదీయ చరణ స్మరణం విశుద్ధే పంచాశదబ్దమధునా సవయోద్ధరూప ససర్జ మనసా సనగం సనంగా భూయ సనాతన మునింద్ర సనత్ కుమార హే సృష్టి కర్మణి రుదేన నియోజ్యమానాః భక్తాద భక్తి రసిగా జగగోర్ణవాణి ప్రగోపముదిదో ప్రతిరుందతోస్య బ్రోమత్యతో జన్మిడో భవదేగ దేశగ నామాని మే గురుపదాని సమారించేతి ఆదౌరులోద కిలతేన సరుద్ర నామా ఏకాదశ భయదయా చ విభిన్న రూపం రుద్రం విదాయతైతా వనితా చ దత్వా తావంతరత్య చ పదాని భవ ప్రణున్నగ ప్రాణ ప్రజా విరచనాని చ సాదరంగం రుద్రాభిషిష్ట భయదాకృతి రుద్ర సంఘ సంపూర్యమాన భువన త్రిపీడ చేతాగ మానవ ప్రజా మంగళాయే ఆసష్టతం కమలపూర్వదీరితాత్మా పశ్చాత సర్గరసికస్య మరీచిరత్రిः తత్రాగిరాగ్రతముని పులగ పులస్తిగ అంగాదగాయద మృగచ్చ వసిష్ఠదశో శ్రీనారదచ్చ భగవాన్ భవదంత్రిదాసగ ధర్మాధికార జన్నద కర్దమం చ వాణిం విదాయ విదిర గజ సంకులో భూత్ తద్బోధిరై సనగదచ్చ ముఖైస్తనూజైః ఉద్బోధిదచ్చ వీరరామతమో విముంచన్నే పురాణ నివహానవి సర్వ విద్యాః గుర్వన్ నిజా జనగణ చతురానలోసో పుత్రేషు దేశ విదిదాయ చ సర్గవృత్తి అప్రాణువంశ భవదా భుజమాశ్రయో గానం ఉపాయమదేగమజో విభజ్య శ్రీపుంసభావమభజన్ మనుదద్వధూభ్యాం తాభ్యాం చ మానుషకులాని వివర్ధయం స్తౌ గోవింద మారుద పురేష్ నిరుంది రోగాని హరయే నమః సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద గోవింద క్రమేణ సర్గే పరివర్తమానే తదా విదివ్యా సనగాలయస్తే భవంతి లోకాయ వికుండ లోకౌ ప్రవేదిరే మారుతమందిరే స మనోజనే శ్రేయస నాద్యైః అనేక వాహే మణిమందిరై చ అనుపమం భగవో నికేత మునీశ్వర ప్రాభురనిరగస్య భవద్దిక్షోన్ భవనం వివేచోనే త్వస్తు జయస్తాన్ విజయోపేరందాం తేషాం చ చిత్తే పరమాప గోపగ సర్వం భవత్రే రణయైవ భూమన్నే లోహానుచిత ప్రజేతో కష్టో యువా దైతకదే భజేత ఇదే ప్రసక్తో భవదా శ్రీ
हरे स्मृते नो स्मृतिने मधुस्ताय तदेददाज्ञाय भवानवाप्तः सगैव लक्ष्म्या भगिरम्बुजाच्च तदेश्वरं चार्पितचारुबाहुवो आनन्दयं स्थानविराममूर्त्या सारकेर्पे सुवदो मुनीन्द्राय अनन्यनादावतभाषदौदो सम्भ्रमयोगेन भवश्रीभिः कुबेरविख्यातकृपं नगादि त्वदीयभृत्या वदकाक्षपातौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्या समुद्बादन कष्टचेष्टौ यमौ च लोकस्य यमादिवाण्यौ हिरण्यपूर्वकशिवोक्किलैकः परो हिरण्याश इति प्रतीतः उभौ भवन्नादमशेषलोकम् तयोर्हिरण्याक्ष मकासुरेन्द्रो रणाय तावन् अनवाप्तवैरी भवत्प्रियां स्वां सलिले निमज्य चचार गर्भात् विनदर्कदावान् जलेशा सदृशां भवन्ता निसंयमभ्रामकवेशयं स्वा भक्तैकदस्य कृपानिदेवं निरन्निरोगान् मधुरालयेश श्रीहरये नमः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द स्वायम्भुवो मनुरतो जनसर्गशीलो दीक्षा महिमसमये सलिले निमग्नां श्रद्धारणावचरणं भवदङ्घ्रिसेवा दुष्टाशयं मुनिजने सकसत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भवकल्पयतत् प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूः अम्बोरुहाच्च तव पादयुगं यचिन्तिते विभो जलमगं पिबं पुरस्तात् अद्याभिमज्जति महे किमगं करोमि एकं तदङ्घ्रियुगलं शरणं यतोऽसि नासापुरात् पुरासमभवसि सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द अंगुष्टमात्र बपुर परिद पुरस्तात् भूयोधकुम्भि सदस समजं बधास्तु अप्रेततापितमुद्दिश्य भवन्तमुच्चैः विस्मयरतां विधिरः सकसो न विस्मये कोसावचिन्त्य महिमा क्रीडुत्थितो मे नासा पुडातिमुपवित् अजितस्य मायाम् इत्थं विचिन्त्य यदिता तरिशैलमात्रः सत्यो भवन्ति न जगत् चिदघोरघोरौ वन्दे निदानमुपगण्य मनसपस्तः सत्यस्थितात् समनयो नमोद्भवन्तः अस्तोत्रमलना परिणत्य भूयः तोयाशयं विपुलमूर्तिरवतरस्व ऊर्ध्वप्रसारि परिदों रवितोदरो मा प्रोक्षिप्तवानगिरव मुखकोरकोणगं पूर्णप्रदीन जलद परिपूर्ण दक्षिणा सोमुनीं शिशिरे अवतेरितत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं प्राम्यतिमिङ्गिलकुलं कलुषोर्निमालम् आविश्य भीषणरवेण रसादलस्ताम् आगम्बयन् वसुमतीम् अगवेशयस्वाम् दृष्ट्वा ददैत्यकदकेन रसातलान्ते संवेशिताम् जडितिकोडकिडिर्बिभो त्वम् आपादुकान् अभिगणय्य सुरारिकेटाने संस्थाङ्गुरेण वसुतम् अगदासलीलौ अभ्यद्वरन्नदतरां रसनाग्रदग्ना युक्तं कुराङ्गितम् विदैवाधिकवीवरात्मा उद्बोधघोरसलिला जलदेदुतञ्जन् क्रीडावरागबबरी स्वरपारिरोगा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द कपटपडुदे नारद मुनि रुचे नन्दन धनुजमपि नन्दौ स्तवबलौ मायावी विष्णो हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् कोसौ कोसाविधि समुनिदर्शितपदग वन्दं सम्प्रापते
नन्दौ सुतमवज्ञाय भगवन्ने महेन् दृष्ट्वा दंसा शिरसि चकितां शेनमगसा पयोदावादाय प्रसमुदयुक्ता हृदविदौ बाणौ दैते त्वमपि गिरिगितो न ततो नियुक्तेन क्रीडन्ने वरदो कुष्ठवियदा రణాలోకौ సుఖ్యాన్ మిలతి సురసంకేతమః నిరంత సంధ్యాద ప్రథమమి విగాత్రా జగదిశే तदोन्मत्ते तस्मिन् तव खलु कदायां त्रिभुवो गदा गादद्भूमौ जनिति पतितायाम् अगभोः मृदुस्मेरास्यस्तु तनुजकुलनिर्मूलनचनौ महाचक्रं स्मृत्वा तदानो रुरुशिषे सोलं कालप्रतिमर्षितैते वृषिजति त्वयि छिन्दत्येन सकलविदस्तं समदनो गणं माये माया जगन्मोहनकरी भवच्चक्रज्योतिष्कनलवनिपादेन विनुते ततो माया चक्रे शान्त मनसौ मुष्टिप्रतिभिर्नन्दमसुरौ करात्रेण शेन श्रवणपदमूले निरवधीः महाकाय सोऽयं तव करसरोजप्रमिदितो कलङ्कृतो वक्रा अबधवृषभे स्वागिदहदिः तरात्वमुत्तम प्रमदवरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः शिवरामन्नध्वरदनो चिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि कृतौ चतुर्गोदारो चोदरयिडा जिह्वायन्ते परमपुरुषकन्ये च चमसा सोमो वीर्यौ मुनीन्द्रैरित्यादि स्तवनमुकुरैर्मूर्तितमनाः मगीरस्यामोऽप्या विमलधरणीत्यादविलसन् तदिष्टं सम्भक्त सुकरसविकारी मधुरिभो निरुन्ध्यारोगं मे सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द